హాయ్ ఫ్రెండ్స్ నేను మీ నెల్లూరు లక్ష్మిని గుడ్ మార్నింగ్ అందరూ ఎలా ఉన్నారు నేనైతే చాలా చాలా బాగున్నాను ఫ్రెండ్స్ మీరందరూ కూడా బాగుండాలి అందులో నేను ఉండాలి అనుకుంటాను ఈరోజు సోమవారం కదా ఫ్రెండ్స్ శివయ్యకి నేను ఈ విధంగా పూజ చేసుకున్నాను ఫ్రెండ్స్ మీకు నచ్చినట్లయితే లైక్ చేయండి షేర్ చేయండి కమెంట్ చేయండి సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్ బాయ్ ఫ్రెండ్స్ ఇంకా పూజలోకి వెళ్ళిపోదామా देवराजसेव्यमानपावनाङ्घ्रिपङ्कजं व्यालयज्ञसूत्रमिन्दुशेखरं कृपाकरं नारदादियोगिवृन्दवन्दितं दिगम्बरं काशिकापुराधिनादकालभैरवं भजे भानुकोटिभास्वरं भवाब्धितारकं परं नीलकण्ठमीस्पितार्धदायकं त्रिलोचनं कालकालमम्बुजाक्षमक्षशूलमक्षरं कासिकापुराधिनादकालभैरवं भजे सूलटङ्कपासदण्डपाणिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयं भीमविक्रमं प्रभुं विचित्रताण्डवप्रियं काशिकपुराधिनादकालभैरवं भजे धर्मसेपाल कर्म पशमोचक सुसर्मदायक विभु स्वर्णवर्ण केशपालशोतांग निर्मल काशिकापुराधिनाद कालभरव भजे भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलस्थिरं समस्तलोकविग्रहं निक्णन्मनोग्नहेम किङ्कणीलसत्कृटिं काशिकापुराधिनादकालभैरवं भजे रत्नपादुकप्रभाभिरामपादयुग्मकं नित्यमद्वितीयमिष्टदैवतं निरञ्जनं मृत्युदर्पणासनं करालद्रंष्टभूषणं काशिकपुरादिनादकालभैरवं भजे अट्टहासभिन्नपद्मजाण्डकोशसन्ततिं दृष्टिपातनष्टपापजालमुग्रशासनं अष्टसिद्धिदायकं कपालमालिकाधरं का काशिकापुराधिनादकालभैरवं भजे भूतसङ्गनायकं विशालकीर्तिदायकं काशीवासिलोकपुण्यपापशोधकं विभुं नीतिमार्गकोविदं पुरातनं जगत्पितं काशिकापुराधिनादकालभैरवं भजे कालभैरवाष्टकं पठन्ति ये मनोहरं ज्ञानमुक्तिसाधकं विचित्रपुण्यवर्धनं शोकमोहदैन्यलोभकोपतापनाशनं ते प्रयान्ति कालभैरवाङ्गसन्निधिन्द्रुवं ते प्रयान्ति कालभैरवाङ्गसन्निधिन्ध्रुवम् इति श्रीमच्छङ्कराचार्यविरचितं कालभैरवाष्ट्यकं सम्पूर्णम् ॐ नमः शिवाय